राम राम राम, नमस्कारः सर्वेभ्यः। येनाक्षरसमां नायमधिगम्यमहेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौतागिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ शब्दानुशासनम्, अथ माहेश्वराणि सूत्राणि ऐ उण ऋलक ए ओं ऐ औच् हयवरट लण न्यमगणनम् झभं घडधश जवगडदश थ फ झ ठ थ चट तव कपै शशसर हल इति माहेश्वराणि सूत्राणि। अद्य पुनरावर्तनं कुर्मः। चतुर्थाध्यायस्य तृतीयः पादः। यः कोऽपि वक्तुम् इच्छति कृपया वदतु। विल् डू द रिविजन् आफ् द फोर्थ् अध्याय तृतीय पाद। हूएवर् वाण्ट्स् टु चाण्ट्। नमस्ते महोदय, अहं वदामि। नमस्ते। यस् प्लीस् स्टार्ट्। विच् सूत्र तु विच् सूत्र तृतीयपादः प्रारम्भः। ओके प्लीस् स्टार्ट् सर्। अतः पाणिनीयसूत्रे सूत्रपाठे चतुर्थाध्यायस्य तृतीयपादः युष्मदस्मदोऽन्युथरस्यां कैच तस्मिन्नणिचयुष्माकास्माकौ तव कमवकावेकवचने अर्घ अर्घात्यत् परावरादमोत्तमपूर्वाच्च दिक्पूर्ववदाष्टैञ्च ग्रामजनपदैकदेशात् कदेशादाण्टादाण्टौ ग्रामजनपदैकदेशाद सादैटौ मध्यसाम्प्रादिके द्वीपादनुसमुद्रं कालाष्टैं श्राद्धे शरदः विभाषारोगान्तपयोः निशाप्रदो निदाप्रदोषाभ्यां च स्वसन्दुश्च सन्धिकेलाद्युतनक्षत्रेभ्योऽ प्रावृषयेण्यः वर्षाभ्यष्टके छन्दसि टैं वसन्ताश्च हेमन्ताश्च सर्वत्राञ्च तलोपश्च सायं चरं प्राङ्घे प्रगेव्येभ्योष्टैङ्कुलौतु च विभाषा पूर्वाङ्घा पराङ्घाभ्यां तत्र जातः प्रावृष्टैष्टप् संज्ञायां शरदो वै पूर्वाह्णा पराह्णार्द्रमूलप्रदोषावस्करादुन् पदपन्त च अमावास्याया वाम् अच सिन्धपकराभ्यां कन् अण्यौ च स्रविष्टा फल्गुन्यनुराधा स्वादि वत्सला साविषजो वां नक्षत्रेभ्यो कृतलब्धकुशलाः प्रायभवः अपजानोपकरणोपनिवेष्टक सम्भोधे तावदेव। Okay, Uttamam Mahodaya. Can you please repeat the 15th Sutra, Panchadashatama Sutra? Swasustutucham. Okay. And 23rd Mahodaya. 23rd. Sayam charam prange pragevyaye pragevyaye सायं चिरं प्राणे प्रदेव्येभ्यः
Okay, it is Sayam Chiram Pranhe Pragevyaye Pyash Kyutyulau Tupcha. That Kyutyulau wasn't clear. Otherwise, very good. Dhanyavada Mahodaya. Once again, I will tell. Sayam Chiram Pranhe Pragevyaye Pyash Kyutyulau Tupcha. Kyutyulau Tupcha. Yes, Kyutyulau Tupcha. Avyayebhyas tutyulau tupcha. Ragevyayebhyas tutyulau tupcha. Yes, dhanyavadaha mahode. Namo namaha. I would like to chant from 101 to the last. Okay, yes, bhagini. Tena proktam tittirivaratantu khandiko khachan काश्यप कौशिकाभ्याम ऋषिभ्याम निनिः कलापि वैशंपायनान्ते वासिभ्यश्च पुराण प्रोक्तेषु ब्राह्मण कल्पेषु शौनकादिभ्यश्चन्दसि कठचर काल्लुक कलापिनोन् छगलिनो ढिलुक पाराशर्यशिलालिभ्याम भिक्षुनट सूत्रयोः कर्मन्दकृशास्वादिनिः तेनैकदिक् तसिश्च उरसो यच्च उपज्ञाते कृते ग्रन्थे संज्ञायां कुलालादिभ्यो वै क्षुद्रा भ्रमरवटरपादपादै तस्येदं प्रथाद्यत् पत्रपूर्वादै पत्राध्वर्युपरिषदश्च हलसीराट्ठक् द्वन्द्वाद्वन्वैरमैथुनिकयोः गोत्रचरणाद्वै सङ्घाङ्कलक्षणेष्वैयामण् सङ्घाङ्कलक्षणेष्वैयामण् शाकलाद्वा छन्दो गौथिकयाज्ञिकबहुचरटायः न दण्डमानवान्ते वासिषु रैवतिकादिभ्यश्च कौपिञ्जलहास्तिपदादण आथर्वणिकस्येकलोपश्च तस्य विकारः अवयवे च प्राण्योषधिवृक्षेभ्यः बिल्वादिभ्योन् कोपधाच्च त्रपुजतुनोः शुक् ओरै अनुदात्तादिश्च पलाशादिभ्यो वा शम्याश्लै मयद्वैतयोर्भाषायामभक्ष्याच्छादनयोः नित्यं वृद्धशरादिभ्यः गोश्च पुरीषे पिष्टाच्च संज्ञायाङ्कन् व्रीहे पुरोडाशे असंज्ञायां तिलयवाभ्याम् व्यच्छन्दसि नोत्वद्वर्ध्रबिल्वात् तालादिभ्योन् जातरूपेभ्यः परिमाणे प्राणिरजतादिभ्योश्च तत्प्रत्ययात् क्रीतवत्परिमाणात् उष्ट्राद्वि मुहोर्नयोर्वा एण्याढै गोपयसोर्यत् द्रोश्च माने वयः फले लुक् प्रक्षादिभ्योन् जं वा लुक् च हरितक्यादिभ्यश्च कंसीय परशव्ययोर्ययौ लुक् च कंसीय परशव्ययोर्ययौ लुक् च युष्मध्ये मन्तासम्भूते ग्रामाद्धे तु तेन रथात् पलाशिभ्यो द्रोश्चाष्टौ इति पाणिनीयसूत्रपाठे चतुर्थाध्यायस्य तृतीयः पादः धन्यवादाः भगिनि क्यान् यु प्लीज् रिपीट् द 150th सूत्र 150 द्वयचश्चन्दसि
द्वयचश्चन्दसि ओके द्वयचश्चन्दसि धन्यवादः भगिनि धन्यवादः Is there anybody else who wants to chant Chaturtha Adhyayasya Tritiyah Padah? Madam, I will chant from 1 to 51. I can't hear you, Mahodaya. Huh. Madam, I would like to say, I wanted to get you a nod for that. I wanted to chant from 1 to 51. Okay, yes, yes. Yes. Please start now. Yes, yes. अतः पाणिनीयसूत्रपाठे चतुर्थ्याध्याये तृतीयः पादः युष्मदस्मदोरन्यतरस्यां कञ्च तस्मिन्ननि च युष्माकास्माकौ तव कमम का कवेकवचने अर्धाद्यत् परावरादमोत्तम पूर्वाच्च दिक्पूर्वपदाट्टञ्च ग्रामजनपदैकदेशादङ्टौ मध्यान्मः असाम्प्रतिके द्विपादनु समुद्रं यङ् कालाट्टै श्राद्धे शरदः विभाषा रोगातपयोः निशाप्रदोषाभ्याञ्च श्वसस्तुच्च सन्धिवेलाद्युतुनक्षत्रेभ्यो न प्रावृष येण्यः वर्षाभ्यष्ठक् छन्दसि टङ् वसन्ताच्च हेमन्ताच्च सर्वात्राञ्च तलोपश्च गायं चिरं प्राण्ये प्रगेव्येयेभ्यश्चुट्युलौ तुच्च सायं चिरं प्राण्ये प्रगेव्ययेभ्यश्चुट्युलौ तुच्च विभाषा पूर्वाह पराह्भ्यां तत्र जातः प्रावृष्ठम् संज्ञायां शरदो वै पूर्वाह्ना पराह्नार्द्रामूल प्रदोषावस्कारद्वुन् पतः पन्त च अमावास्याया वा अच सिन्द्वपकराभ्यां कन् अणङौ च श्रविष्टा पल्गुन्यनुराधा वा स्वाति तिष्य पुनर्वसु हस्तविशाखा षाडा बहुलाल्लुक् स्थानात्तगोशालकरशालाश्च वत्सालाबिजदश्व युक्षत विषजो वा नक्षत्रेभ्यो बहुलं कृतलब्धक्रीतकुरुशालः प्रायभवः उपजानुपकर्णोपनिवेष्टक् सम्भूते कोशाढ्यै कालात् साधु पुष्प्य पच्यमानेषु उक्ते च आश्वयुज्यावै ग्रीष्मवसन्तादन्यतरस्यां दये मृणे कालाप्यश्वत्तयव भुसाद्वुन् ग्रीष्मवरसाद्वै संवत्सरा गृहायणीभ्याण्टञ्च व्याहरति मृगः ततस्य सोढं तत्र भवः दिगादिभ्यो यत् शरीरावयवाच्च धृतिकृक्षिकलशिवस्त्यस्त्यस्य हेर्णै ग्रीवाभ्यो न गम्भीराज्ञः अव्ययीभावाश्च अन्तपूर्वपदाट्टं ग्रामात् पर्युनुपूर्वात् जिह्वामूलाङ्गुलेश्च वर्गान्ताच्च अशब्दे यत्कावन्यतरस्य कर्णललाटात् कनलङ्कारे तस्य व्याख्यान इति च व्याख्यातव्यनाम्नः बह्वचोऽन्तोदात्ताट्टैं कृतुयज्ञेभ्यश्च अध्यायेष्वर्षेः पौरोडाशपुरोडाशाष्ठन् छन्दसो यदनौ
वज्र ब्राह्मण प्रथमाद्वर पुरश्चरण नामाख्याटक अनृण गयनादिभ्यः तत आगतः तखायास्तानेभ्यः शुञ्जिकादिभ्योन विद्यायोनिसम्बन्धेभ्यो वै ऋतष्टङ् पितृयश्च गोत्रादङ्क्वत् हेतुमनुष्येभ्योऽन्यतरस्यां रूप्यः मायच्च प्रभवति विदुराज्ञः तद्गच्छति प्रतिदूतयोः अभिनिष्क्रामादिद्वारम् अधिकृत्य कृते ग्रन्थे विशुक्रन्दयमसभ द्वन्देन्द्रजनानि दिव्यश्च सोऽस्य निवासः अभिजनश्च आयुधजीविभ्यश्च पर्वते शण्डिकादिभ्योऽन्यः सिन्धु तक्षशिलादिभ्यो नगौ तुदीशलातुर वर्मति कूचवाराडक्चण्डङ्यकः भक्तिः अचिताद देशकालाट्टक् महाराजाट्टं वासुदेवार्जुनाभ्यां वन् गोत्रक्षत्रियाख्येभ्यो बहुलं वै जनपदिनां जनपदवत् सर्वं जनपदेन समानशब्दानां बहुवचने तेन प्रोक्तं तित्तिर वरतन्तु खण्डिको काच्छन् काश्यप कौशिकाभ्यां ऋषिभ्यां निनिः कलापि वैशम्पायनान्तेवासिभ्यश्च पुराणप्रोक्तेषु ब्राह्मणकल्पेषु शौनकादिभ्यश्छन्दसि कटचरकाल्लुक् कलापि नोन् छगलिनो दिनुक् पाराशर्यशिलालिभ्यां भिक्षुनटसूत्रयोः कर्मन्दकृशाश्वादिनिः तेनैकदिक् स्तशिश्च उरसो यच्च उपज्ञाते कृते ग्रन्थे संज्ञायां कुलालिदिभ्यो वै क्षुद्राभ्रमरवटरपादपाधङ् तस्येदं रथाद्यत् पत्रपूर्वादै पत्राद्वर्युपरिषदश्च हलासीराट्टक् द्वन्द्वाद्वन् वैरमैथुनिकयोः गोत्रचरणाद्वै सङ्गाकलक्षणेष्वङ्गमण शाकलाद्वा छन्दो गौक्तिकयाज्ञिक बृह्वृच नटाज्ञः न दण्डामाणवान्ते वासिषु रेवतीकादिभ्यश्च कौपिञ्जलहास्ति पदादन् आतर्वणिकस्येकलोपश्च तस्य विकारः अवयवे च प्राणयोषधि वृक्षेभ्यः. धन्यवादाः महोदय. ऐ कुडन्ट् हियर् यू इन् बिट्वीन्. Yeah, from where, madam? There is from which sutram you are not able to hear? Only in the last a few sutras I just missed. But very well tried. I think, like our teacher always says, with just a bit more practice, we'll be able to correct all our mistakes here. So yes, sir, Mahodaya, just a bit more practice, and yeah, we can chant very well at that time. Okay. Yes, धन्यवादाः महोदय.